सूर्यारिष्टेतु संप्राप्ते सूर्यपूजाञ्च कारयेतु सूर्यध्यानं प्रवक्ष्यामि आत्मपीडोप शान्तये साङ्गं सायं सवाहं सशक्तिं पत्ने पुत्रोरिवासमेत मंडपमध्ये सूर्यग्रहमावाहयामि स्थापयामि पूजयामि रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्यां प्रतरं रक्तच्छत्रध्वजपताकाशोभितं च सूर्यग्रहम् आवाहयामि स्थापयामि पूजयामि तथानो आदित्यादिनवग्रहदेवताभ्यो नमः नक्षत्रयानस्य चिरञ्जीवः राजशेखरनामधेयस्य सूर्यग्रहदोषपरिहारं निवृत्तिसिद्धिरस्तु नित्यश्रेयस्तेषमङ्गलान् होन्तो मन्तो सन्तमश्रेयस्सुमस्त सन्मङ्गलान् होन्तो मन्तो परालो द्वितीयग्रहदेवताभ्यो नमः चन्द्रग्रहदेवतामादिभ्य ॐ आप्यायस्य वसमेनुते विश्वजा स्वामवृष्टियं भवां वागस्य सङ्घते चन्द्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतमाल्याम्बरं श्वेतच्छत्रध्वजपताकाशोभितं च चन्द्रग्रहदेवतामादिभ्य చెప్పండి ఇద్దరు కూడా చంద్రారిష్టేతు సంప్రాప్తే చంద్రపూజాంచ कारयेतु చంద్రధ్యానం ప్రవక్ష్యామి మనఃపీడోప శాంతయే సాంగం సాయనం సమాన్ సత్తుపత్నే పుత్రపరివారసమేతం सूर्यग्रहस्य आग्नेय दिग्भागे चंद्रग्रहमावाहयामि स्थापयामि पूजयामि चंद्रग्रहम् आवाहयामि स्थापयामि पूजयामि चंद्रग्रहदेवताभ्यो नमः चन्द्रानुकूल्यता फलसिद्धिरस्तु।